ये आवाज है भरोसे का, सच क्या है? ओम श्री परमात्मे नमः। अथो द्वितीयोऽध्यायः। सांख्य योग। संजय उवाच तं तथा कृपयाविष्टमसृपन्नाकुलेक्षणं विषीदन्तमिदं वाक्यमुवाच मधुसूदनः। श्रीभगवानुवाच कृतस्त्वाकस्मलमिदं विषमे समुपस्थितम् अनार्यजुष्टमस्वर्गमकीर्तिकरमर्जुन। क्लब्यं मास्मगमः पार्थ नैतत्तूयो प्रपद्यते। क्षुद्रं हृदय दौर्बल्यं त्यक्ततिष्ठ परन्तप। अर्जुन उवाच कथं भीष्ममहं संख्ये द्रोणं च मधुसूदन। ईशुभिः प्रतिजोष्यामि पूजार्हावरिसूदन। गुरुन् हत्वा हि महानुभावान् श्रेयो भोक्तुं भक्ष्यमपि इह लोके। हत्वार्थकामंस्तु गुरुनैव भुञ्जीय भोगान् रुधिरप्रगीर्धान्। न चैदविद्मुः कतरन्नो गरीयो यदा वा जयेम यदि वा नो जयेयुः। जानेव हत्वा न जिजीविषाम स्ते अवस्थिताः प्रमुखे धार्तराष्ट्राः। कर्पन्न दोषोपहत स्वभावः पुच्छामि त्वं धर्मसमूढचेताः। यच्छ्रेयः स्यान्निश्चितं ब्रूहि तन्मे शिष्यस्ते अहं सधिमं त्वं प्रपन्नम्। न हि प्रपश्यामि ममापनुद्यात् यच्छोकमुच्छोषणमिन्द्रियाणम्। अवाप्य भूमावसपत्नमृद्धं राज्यं सुराणामपि चाधिपत्यम्। संजय उवाच एवमुक्तः हृषीकेशं गूढकेशः परन्तप। न जोश्च इति गोविन्दमुक्ततृष्णिं बभूवः। तमुवाच हृषीकेशः प्रहसन्निव भारत। सेनयोरुभयो मध्ये विषीदन्तमिदं वचः। श्रीभगवानुवाच अशोच्याननुशोचस्तं प्रज्ञावादंश्च भाषसे। गतासून गतासूंश्च ज्ञानुशोचन्ति पण्डिताः। न तेवाहं जतुनासं न त्वं नेमे जनाधिपाः। न चैव न भविष्यामः सर्वे वयमेतः परम्। देहि नो अस्मिन् यथा देहे कौमारं यौवनं जरा। तथा देहान्तरप्राप्ति धीरस्तत्र न मुह्यति। मात्रा स्पर्शास्तु कौन्तेय शीतोष्णो सुखदुःखदाः। आगमापायिनो नित्यः स्थितिक्षुस्व भारत। जङ्हि न व्यथयन्ते ते पुरुषं पुरुषर्षव। समदुःखसुखं धीरं स्वमृतत्वाय कल्पते। नासतो विद्यते भावो नाभावो विद्यते सतः। उभयोरपि दृष्टो अन्तस्थो न योस्तत्त्वदर्शिभिः। अविनाशी तु तद्विद्धि येन सर्वमिदं ततम्। विनाशमव्ययस्यास्य न कश्चित् कर्तुमर्हति। अन्तवन्त इमे देहा नित्यस्यक्ताः शरीरिणः। अनासीनो अप्रमेयस्य तस्माद्युध्यस्व भारत। ज एनं वेति हन्तारं जैश्चैनं मन्यते हतम्। उभौ तौ न विजानीतो नायं हन्ति न हन्यते। न जायते म्रियते वा कदाचिन् नायं भूत्वा भविता वा न भूयः। अजो नित्यः शाश्वतो अयं पुराणो न हन्यते हन्यमाने शरीरे। वेदाविनाशिनं नित्यं ज एनमजमव्ययम्। कथं स पुरुषः पार्थ कं घातयति हन्तिकम्। वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि। तथा शरीराणि विहाय जीर्णा नैनानि संयाति नवानि देहि। नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावकः।
न चैनं क्लेदयन्त्यापो न शोषयति मारुतः अछेदो अयमदाह्यो अयमक्लेद्यो अश्वस एव च नित्यः सर्वगतः स्थाणु रजलो अयं सनातनः अव्यक्तो अयमचिन्त अयमविकार्यो अयमुच्यते तस्मादेवं विदितैनं नानुशोचितुमर्हसि अथ चैनं नित्यजातं नित्यवामन्यस्य मृतं तथापि त्वं महाबाहो नैवं शोचितुमर्हसि जातस्य हि ध्रुवमृत्यु ध्रुवं जन्म मृतुस्य च तस्मात् परिहार्यार्थे न त्वं शोचितुमर्हसि अव्यक्तादीनि भूतानि व्यक्तमध्यानि भारत अव्यक्तनिधनान्येव तत्र का परिवेदना आचार्यवत् पश्यति कश्चिदेन आश्चर्यवत् वदति तथैव चान्यः आश्चर्यवाचैनमन्यः शृणोति श्रुत्वाप्यनं वेद स नैव कश्चित् देहि नित्यमबद्धो अयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि स्वधर्ममपि चावेक्ष्य न विकम्पितुमर्हसि धर्माधियुद्धात् श्रेयोऽन्यत्र क्षत्रियस्य न विद्यते यदृच्छया चोपपन्नं स्वर्गद्वारमपावृतम् सुखिनः क्षत्रियाः पार्थ लभन्ते युद्धमिदृशम् अथोच्चेत्त्वमिमं धर्मं संग्रामं न करिष्यसि ततः स्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि अकीर्तिं चापि भूतानि कथयिष्यन्ति ते अव्ययम् सम्भावितस्य चाकीर्तिर्मरणादतिरिच्यते भयद्रणादुपरतं मंसन्ते त्वं महारथाः जेषां च त्वं बहुमेतो भूत्वा जास्यसि लाघवम् अवाच्यवादांश्च बहून् वदिष्यन्ति तवाहिताः निन्दन्तस्तव सामर्थ्यं ततो दुःखतरं नु किम् हतो वा प्राप्स्यसि स्वर्गं जित्वा वा भोक्ष्यसे महीम् तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयाः सुखदुःखे समे कृत्वा लाभलाभौ जयाजयो ततो युद्धाय युज्यस्व नैवं पापमवाप्स्यसि एषा ते अविहितो साङ्ख्यो बुद्धियोगे स्थिमं शृणु बुद्ध्या युक्तो जया पार्थ कर्मबन्धं प्रहस्यसि नेहाभिक्रमनाशो अस्ति प्रत्यवायो न विद्यते स्वल्पमप्यस्य धर्मस्य त्रायते महतो भयात् व्यवसायित्मिका बुद्धिरेकेह कुरु नन्दन बहुशाखा ह्यनन्तास्त बुद्धयो व्यवसायिनम् जामिमं पुष्पितं वाचं प्रवदन्ते विपश्चिताः वेदवादरतः पार्थ नान्यदस्तीति वादिनि कामात्मानं स्वर्गपरा जन्म कर्म फलप्रदं क्रियाविशेषबहुलं भोगैश्वर्यै गतिं प्रति भोगैश्वर्यः प्रसक्तानां तया प्रहूतचेतसां व्यवसायित्मिका बुद्धिः समाधौ न विधीयते त्रैगुण्य विषया वेदा नैस्त्रिगुणे भवार्जुन निर्द्वन्द्वो नित्यसत्त्वस्तो निर्योगक्षम आत्मवान् जावानर्थ उदपाने सर्वतः सम्प्लुतोदके तावन् सर्वेषु वेदेषु ब्राह्मणेषु विजानतः कर्मण्यवाधिकारस्ते मा फलेषु कदाचन मा कर्मफल हेतुर्भूर्मा ते सङ्गोऽस्तु कर्मणि योगस्ताः कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय सिद्धा सिद्धौ समो भूत्वा समत्वं योग उच्यते दूरेण ह्यवरं कर्मं बुद्धियोगास् धनञ्जय बुद्धौ शरणमनिच्छ कृपणाः फलहेतवः बुद्धिर्युक्तो जहातिह उभे सुकृत दुष्कृते तस्मात् योगाय युजस्य योगी कर्मसु कौशलम् कर्मजन् बुद्धियुक्ता हि फलं त्यक्ता मनीषिणः जन्मबन्ध विनिर्मुक्तः पदं गच्छन्त नामयम् यदा ते मोहकलिकं बुद्धि व्यतितरिष्यति तदा गन्तासि निर्विद्यं श्रुतव्यस्य श्रुतस्य च श्रुति विपत्तिपन्ना ते यदा स्थास्यति निश्चला समाधावचलाय बुद्धिस्तदा योगमवाप्स्यसि। अर्जुन उवाच स्थितप्रज्ञस्य का भाषा समाधिस्थस्य केशव स्थितधीः किं प्रभासते किमासीत व्रजेत किम्। श्रीभगवान् उवाच प्रजहाति यदा कामान् सर्वान् पार्थो मनोगतान्
आत्मनैवात्मना तुष्टः स्थितप्रज्ञोस्तदुच्यते दुःखे नो स्वन्विगतमनाः सुखे सुविगतस्पृहाः वीतरागभयक्रोधः स्थितधीमुनिरुच्यते जः सर्वत्रानभिस्नेहस्ततत्प्राप्य शुभाशुभम् नाभिनन्दन्ति न दृष्टि तस्य प्रज्ञा प्रतिष्ठिता यदा संहरते चायं कुर्म अङ्गानिव सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता विषया विनिवर्तन्ते निराहारस्य देहिनः रसवर्जं रसोऽप्यस्य परं दृष्ट्वा निवर्तते यतो ह्यपि कुन्तेय पुरुषस्य व्यवस्थितः इन्द्रियाणि प्रमाथीनि हरन्ति प्रसभं मनः तानि सर्वाणि संयम्य युक्त आसितमत्परः वशे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ध्यायतो विषयन् पुंसः सङ्गस्तेषुपजायते सङ्गं सञ्जायते कामः कामात् क्रोधोऽभिजायते क्रोधा भवति सन्मोहः सन्मोहात् स्मृतिविभ्रमः स्मृतिभंसात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति रागद्वेषो वियुक्तैस्तु विषयानीन्द्रियश्चरन् आत्मवशै विधेयात्मा प्रसादमधिगच्छति प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नचेतसा ह्यासु बुद्धिपर्यवतिष्ठते नास्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना न चाभावयतः शान्तिरशान्तस्य कुतः सुखम् इन्द्रियाणां हि चरतां जन्म नो अनुविधीयते तदस्य हरति प्रज्ञं वायुर्नावमिवाम्भसि तस्मात् यस्य महाबाहु निगृहीतानि सर्वशः इन्द्रियाणि इन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता यानि सा सर्वभूतानां तस्यां जागर्ति संयमी यस्यां जागृति भूतानि सा निशा पश्यतो मुनेः अपूर्यमानमचलप्रतिष्ठं समुद्रमाप प्रविशन्ति यद्वत् तद्वत् कामाजं प्रविशन्ति सर्वे स शान्तिमाप्नोति न कामकामी विहाय कामन् यः सर्वान् पुंश्चरति निःस्पृहः निर्ममो निरहङ्कारः स शान्तिमधिगच्छति एषा ब्राह्मी स्थितिः पार्थ नैनं प्राप्य विमुह्यति स्थित्वा स्यामन्धकारे अपि ब्रह्म निर्वाणमृच्छति ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषेषु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे सांख्ययोग नामो द्वितीयोऽध्यायः। ये आवाज है भरोसे का, सच क्या है?